प्रथमं श्लोकं पठामः। न भूमिर्न तोयं न तेजो न वायुः न खन्नेन्द्रियं वा न तेषां समूहः अनेकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। आत्मानात्मनोः अध्यासः एव न संभवति इति पूर्वपक्षिणः आक्षेपः अस्माभिर्दृष्टः। तम् आक्षेपं समादधन् सिद्धान्ती अध्यासस्य सद्भावं साधयति। तत्र अहं मनुष्यः कर्ता भोक्ता इतीयं प्रतीतिः सर्वजनीना वर्तते। इयं प्रतीतिः स्मृतिर्वा प्रमा वा भ्रमः वा इति विकल्प्यते। इयं प्रतीतिस्तावन्न स्मृतिः इति सिद्धान्तिना पूर्वमुक्तम्। तर्हि इयं प्रमा भवितुमर्हति वा इति चेत् इयं प्रमा अपि न भवितुमर्हति। कुतः? प्रथमो हेतुः श्रुतिविरोधात्। अहं मनुष्यः इति या प्रतीतिर्वर्तते सा श्रुतिप्रमाणविरुद्धा। न केवलम् इयं प्रतीतिः श्रुतिप्रमाणविरुद्धा अपि तु युक्तिविरुद्धा अपि इति इदानीं प्रदर्श्यते। तत्र काश्चन युक्तयः अस्माभिः पूर्वमेव दृष्टाः। तत्र ज्ञानस्य यः भेदो वर्तते, ज्ञाने या भेदप्रतीतिर्वर्तते, घटज्ञानं पटज्ञानम् इति ज्ञाने भेदः प्रतीयते। सिद्धान्ती किं वदति इति चेत् इयं भेदप्रतीतिः उपाधिपरामर्शम् अन्तरेण न भवति। यस्मात् उपाधिपरामर्शम् अन्तरेण इयं भेदप्रतीतिः न भवति, तस्मात् ज्ञानस्य स्वरूपे भेदो नास्ति इत्यतः ज्ञानम् एकमेव इति सिद्धान्तिनः अभिप्रायः आसीत्। तत्र पूर्वपक्षी प्रतिबन्धिम् उद्घाटयति। प्रतिबन्धी नाम कश्चन आक्षेपः।
यदा सिद्धांती स्वाभीष्टसिद्ध्यर्थं कांचित् युक्तिम् अभ्युपगच्छति, कयाचित् युक्त्या सिद्धांती स्वाभीष्टं साधयति, तदा पूर्वपक्षी किं वदति इति चेत् यदि इयं युक्तिः अभ्युपेयते तर्हि सिद्धांतिनः स्वाभीष्टं तु सिद्ध्यति, किन्तु अन्यत्र क्वचित् अनया एव युक्त्या अनिष्टं किंचित् प्रसज्जते इति यः आक्षेपः सः प्रतिबंधी इत्युच्यते। सिद्धांतिना यया युक्त्या स्वाभिप्रेतं ससाधयिषितं तया एव युक्त्या क्वचिदन्यत्र सिद्धांतिनः स्वाभिप्रेतसदृशं सिद्धांतविरुद्धं किंचित् प्रसज्जते इति यः आक्षेपो वर्तते सः प्रतिबंधी इत्युच्यते। यथा अधुना सिद्धांतिना किमुक्तं, यद्यपि ज्ञानभेदप्रतीतिर्वर्तते किन्तु सा प्रतीतिः न स्वरूपभेदं प्रयोजयति। प्रतीतौ सत्यामपि ज्ञानस्य स्वरूपे भेदो नास्ति इति सिद्धांतिनः अभिप्रायः। तदा पूर्वपक्षी वदति, यदि भेदप्रतीतौ सत्यामपि ज्ञाने भेदः नास्ति तर्हि तथैव घटादौ अपि अभ्युपेयं भवति। अयं घटः सः घटः इति घटयोः भेदप्रतीतिर्यः वर्तते तत्रापि घटस्य भेदः नास्ति। घटभेदप्रतीतौ सत्यामपि घटव्यक्तौ भेदः नास्ति इत्यायाति इति पूर्वपक्षिणः आशयः। अयमेव प्रतिबंधी इत्युच्यते। तदा सिद्धांती ब्रवीति, अत्र एवं न वक्तुं शक्यते। घटे या भेदप्रतीतिर्वर्तते सा भेदप्रतीतिः उपाधिपरामर्शम् अंतरेण एव भवति। तस्मात् द्वयोः घटयोः मध्ये यः भेदः प्रतीयते तत्र भेदप्रतीत्या स्वरूपतो भेदः अंगीकार्यो भवति। कुतः? तत्र उपाधिपरामर्शम् अंतरेण एव भेदः प्रतीयते, किन्तु ज्ञाने तथा नास्ति। ज्ञाने यो भेदः प्रतीयते सः उपाधिपरामर्शम् अंतरेण न भवति इत्यनयोः भेदः।
तस्मात् पूर्वपक्षिणा यः प्रतिबंधी गृहीतः सः अप्रामाणिकः इति सिद्धांती ब्रवीति। पश्यताम्, उपाधिपरामर्शम् अंतरेण स्वतः एव घटात् घटान्तरस्य भेद प्रतीतेः तत्प्रतिबन्धिग्रहासंभवात्। घट विषये या भेद प्रतीतिर्भवति सा उपाधिपरामर्शम् अंतरेण एव भवति। तस्मात् प्रतिबन्धिग्रहः न संभवति इत्यस्माकं मते कोऽपि दोषः नास्ति। प्रत्युत यदि पूर्वपक्षी यदि उपाधिपरामर्शे सत्यपि भेदम् अभ्युपेति तर्हि पूर्वपक्षिणः मते एव प्रतिबंधी स्यात् इति सिद्धांती समाधत्ते। आकाशकालदिशामपि नानात्वापत्तेश्च। यदि पूर्वपक्षी वदति उपाधिपरामर्श सद्भावे अपि स्वरूपतः भेदः अंगीकार्यः इति पूर्वपक्षी वदति चेत् तर्हि किमायातम् आकाशे यः भेदप्रतीतिर्वर्तते यथा घटाकाशः मठाकाशात् भिन्नः, घटाकाशः करकाकाशात् भिन्नः इति आकाशे भेदप्रतीतिर्भवति। किन्तु इयं भेदप्रतीतिः उपाधिपरामर्शम् अंतरेण न भवति। तत्र उपाधिपरामर्शो वर्तते। घटः, करकः इत्येवम् उपाधिपरामर्शः वर्तते। उपाधिपरामर्शसहिता एव इयं भेदप्रतीतिर्भवति। तस्मात् यदि भेदपरामर्शे सत्यपि स्वरूपतो भेदं स्वीक्रियते चेत् अत्रापि स्वरूपतः भेदः स्वीकार्यो भवति। घटाकाश मठाकाशयोर्मध्ये स्वरूपतो भेदः स्वीकार्यः स्यात्। किन्तु इदं तु पूर्वपक्षिणः अपि न सम्मतः। पूर्वपक्षिणः अपि इदं न अभीष्टम्। तस्मात् पूर्वपक्षिणः मते एव दोषो वर्तते इति समाधानम्। आकाशकालदिशाम् अपि नानात्वापत्तेश्च। यदि उपाधिपरामर्शे सत्यपि स्वरूपतो भेदः इत्युच्यते चेत् तर्हि आकाशकालदिशाम् अपि स्वरूपतो भेदः स्यात्। किन्तु तथा अभ्युपगन्तुं न शक्यते। तस्मात् यत्र यत्र उपाधिपरामर्शम् अंतरेणैव भेदप्रतीतिर्वर्तते तत्रैव भेदः अंगीकर्तुं शक्यते। यत्र
उपाधिपरामर्शसहिता भेदप्रतीतिर्वर्तते तत्र स्वरूपतो भेदः नास्ति इत्यतः ज्ञाने कोऽपि भेदः नास्ति, ज्ञानस्य स्वरूपे भेदः नास्ति इत्येतत् सिद्धं भवति। तस्मात् ज्ञाने या भेदप्रतीतिर्वर्तते सा स्वरूपतो भेदस्य ग्राहिका न भवति, किन्तु सा भेदप्रतीतिः उपाधिकृता भवति इत्यभिप्रायः। अपरा अपि युक्तिः अहं कर्ता इत्यादिर्या प्रतीतिः सा प्रमाण भवितुमर्हति इत्यत्र अन्याः अपि युक्तिः प्रदर्श्यन्ते, अन्याः अपि युक्तयः प्रदर्श्यन्ते। कर्तृत्वादेः वास्तवत्वे अनिर्मोक्षप्रसंगात्, यदि कर्तृत्वादयः कर्तृत्वादीनि यदि वास्तवानि भवन्ति तर्हि तेषां निवृत्तिः कदापि न भवितुमर्हति। यत् सत्यं तत् कदाचिन्न निवर्तते, तस्य निवृत्तिर्नास्ति चेत् अनिर्मोक्षप्रसंगः स्यात्। यावत् कर्तृत्वं वर्तते तावत् संसारोऽपि स्यात् इत्यतः अनिर्मोक्षप्रसंगः अस्मादपि कर्तृत्वादीनां भ्रान्तित्वं स्वीकार्यं भवति। स्वप्रकाशानभ्युपगमे च जगदान्ध्यप्रसंगात् आत्मनः स्वप्रकाशत्वम् अंगीकार्यं भवति। अस्माकम् अहं जडः इति या प्रतीतिर्वर्तते, आत्मनः जडत्वं यद्भासते तत् प्रामाणिकं न भवितुमर्हति। कुतः? आत्मा स्वप्रकाशः चिन्मात्ररूपः। यदि आत्मनः स्वप्रकाशत्वं न स्वीक्रियते तर्हि जगदान्ध्यप्रसंगः स्यात्। नाम अनात्मा तु अप्रकाशस्वरूपः, अनात्मनि चैतन्यं नास्ति, ज्ञानं नास्ति। यदि आत्मनि अपि स्वप्रकाशत्वं नास्ति तर्हि कः जगद्भासयति? इति वक्तुं न शक्यते। तस्मात् जगदान्ध्यप्रसंगः स्यात्। जगदान्ध्यप्रसंगस्य निवृत्त्यर्थम् आत्मनः स्वप्रकाशत्वं स्वीकार्यं भवति। आत्मनः स्वप्रकाशत्वानंगीकारे जगतो दृश्यजातस्य आन्ध्यप्रसंगात् नाम व्यवहारानुपपत्तेः। जगदान्ध्यप्रसंगः नाम जगतः व्यवहारानुपपत्तिः। प्रकाशं विना ज्ञानं विना व्यवहारः नोपपद्यते। सर्वस्यापि जगतो मायिकत्वेन जडस्य प्रकाशत्वासंभवात् सर्वं जगत् मायाकार्यं भवति। तस्मात् सर्वं जगत् जडम्, जडस्य प्रकाशत्वं नास्ति।
आत्मनः अपि अस्वप्रकाशत्वेन प्रकाशान्तरसापेक्षस्य प्रकाशत्वायोगात् जगद्व्यवहारलोपप्रसंगात् अनात्मा तु अप्रकाशः। यदि आत्मा अपि अप्रकाशो भवति तर्हि आत्मा अपि प्रकाशान्तरसापेक्षो भवेत्। आत्मनः प्रकाशनार्थम् अन्यः प्रकाशः अपेक्षितो भवेत्। किन्तु अन्यः कः प्रकाशः इति वक्तुं न शक्यते। अनात्मा तु आत्मानं प्रकाशयितुं न शक्नोति तस्य अप्रकाशत्वात्। तस्मात् तत्र अन्यः प्रकाशः न स्यात् इत्यतः प्रकाशान्तररहितत्वात् प्रकाशान्तराभावात् तत्र जगदान्त्यप्रसंगः स्यात् इत्यतः आत्मनः स्वप्रकाशत्वं स्वीकार्यं भवति। परमप्रेमास्पदत्वेन च तस्य आनन्दरूपत्वात् आत्मा आनन्दरूपः। तत्र का युक्तिः इत्युक्ते परमप्रेमास्पदत्वेन इति। यथा पंचदश्यामुक्तम् इयमात्मा परानन्दः परप्रेमास्पदो यतः। परप्रेमास्पदं यतः मानभूवं हि भूयासम् इति प्रेमात्मनीक्ष्यते तत्प्रेमात्मार्थमन्यत्र नैव मन्यार्थमात्मनि अतस्तत्परमं तेन परमानन्दतात्मनः इति पंचदश्याः प्रथमे प्रकरणे एव अस्ति। आत्मा परमानन्दः तत्र हेतुः परप्रेमास्पदत्वात्। परप्रेमास्पदत्वात् इत्युक्ते अन्यानपेक्षप्रेमविषयत्वात् इत्यर्थः। सर्वम् अनात्मा अनात्मनि यः यत् प्रेम वर्तते तत् अन्यानपेक्षं न भवति। अनात्मनि यः प्रेमो दृश्यते सः सुखविषयक इच्छा हेतुको भवति। मम सुखे इच्छा वर्तते किन्तु तत्सुखप्राप्त्यर्थं कश्चन विषयः अपेक्षितः इति अनात्मनि इच्छा वर्तते। तस्मात् अनात्मनि या इच्छा वर्तते सा सुखविषयक इच्छाधीनो वर्तते इत्यतः अनात्मा कदापि अन्यानधीनेच्छा विषयो न भवति। किन्तु आत्मा तथा नास्ति। आत्मनि यत् प्रेम दृश्यते तत् कदापि अन्यप्रेमाधीनो न भवति। तस्मात् आत्मा परप्रेमास्पदम् इत्युच्यते। यत् परप्रेमास्पदं भवति तत् आनन्दरूपं सुखरूपम् इति अनुमानम्। तत्र परमप्रेमास्पदत्वम् इत्यस्य अर्थः स्वतः इच्छा विषयत्वेन इत्यर्थः। आत्मा स्वतः इच्छा विषयो भवति। तस्य आत्मनः स्वतस्त्वं नाम अन्यविषयक इच्छा अनधीनत्वम्।
अन्य विषयक इच्छा अनधीन इच्छा विषयत्वं परप्रेमास्पदत्वम्। आत्मा सुखस्वरूपः अन्य विषयकेच्छानधीनेच्छा विषयत्वात् इत्यनुमानम्। आत्मा सुखस्वरूपः, आत्मा इति पक्षः, सुखस्वरूपः इति साध्यम्। तत्र हेतुः अन्यविषयकेच्छानधीनेच्छा विषयत्वात् इति हेतुः। अन्य विषयक इच्छा अनधीन इच्छा विषयत्वात्। यन्नैवं तन्नैवं यथा पुत्रादयः अनात्मानः तथा न भवन्ति इति केवलव्यतिरेकी अनुमानम्। अपरा काचिद्युक्तिः एतावत्यः एव युक्तयः। निर्धर्मक नित्यस्वप्रकाशसुखात्मकः एव आत्मा इत्याद्याः एताभिः युक्तिभिः किं सिद्धं भवति इत्युक्ते निर्धर्मक नित्यस्वप्रकाश सुखात्मकः आत्मा। आत्मा निर्धर्मकः, आत्मनि गुणाः न सन्ति, निर्गुणः इत्यर्थः। नित्यः, स्वप्रकाशः, सुखस्वरूपः आत्मा इति एताभिर्युक्तिभिः सिद्धो भवति। तस्मात् परिशेषात् भ्रान्तिरियम्। एताभिर्युक्तिभिः श्रुतिवाक्यैश्च अहं कर्ता भोक्ता इत्यस्याः प्रतीतेः प्रमात्वं न संभवति। अहं कर्ता इत्यादि प्रतीतिः प्रमाण संभवति इत्येतत् सिद्धम्। इयं स्मृतिर्न भवति, प्रमा अपि न भवति। एवं चेत् पारिशेष्यात् तत्र तृतीयः विकल्पः एव अवशिष्यते। यदि त्रिषु विकल्पेषु प्रथमौ विकल्पौ निराकृतौ निषिद्धौ चेत् तत्र यद् अवशिष्यते तदेव अभ्युपेयं भवति। इत्यतः परिशेषात्, तस्मात् परिशेषात् भ्रान्तिरियम् इति स्थिते तत्कारणम् अपि योग्यं किंचित् कल्पनीयम्। परिशेषात् अहं मनुष्यः, अहं कर्ता, अहं भोक्ता, अहं दुःखी इत्यादीनां प्रतीतीनां भ्रान्तित्वम् आयाति। भ्रान्तिर्यम्, इयं प्रतीतिः भ्रान्तिः इति स्थितिर्भवति। इति स्थिते तत्कारणम् अपि योग्यं किंचित् कल्पनीयं भवति। इयं भ्रान्तिः कार्यभूता भवति। भ्रान्तिः क्वचिदस्ति चेत्
तस्य कारणं किञ्चित् वक्तव्यं भवति। भ्रान्तेः कारणं किम् इति वक्तव्यं भवति। कल्प्यमानं च तत् अद्वितीयात्मनि अध्यस्ततया एव धर्मिग्राहकमानेन सिद्ध्यतीति न जानामीति साक्षिप्रतीतिसिद्धम् अनिर्वाच्यम् अज्ञानमेव तत्। भ्रान्तेः कारणं कल्पनीयं भवति। अत्र कल्पनं नाम अनुमानम्। अनुमानेन भ्रान्तेः कारणं ज्ञातव्यं भवति। कल्प्यमानं च तत् यत् कारणं कल्प्यमानं भवति, अनुमानगम्यं भवति, तत् धर्मिग्राहकमानेन। अत्र धर्मी इत्युक्ते अध्यासस्य भ्रान्तेः कारणं। भ्रान्तेः कारणस्य ग्राहकं यद् मानं वर्तते, यत् प्रमाणं वर्तते अनुमानात्मकं, तेन अद्वितीयात्मनि अध्यस्ततया एव सिद्ध्यति। तत् कल्प्यमानं कारणं सत्यत्वेन न सिद्ध्यति, किन्तु आत्मनि अध्यस्ततया एव सिद्ध्यति। नाम अनुमानेन भ्रान्तेः कारणम् अवगम्यते। इयं भ्रान्तिः कारणपूर्विका भवितुमर्हति, कार्यत्वात्, घटवत् इत्यनुमानम्। अनेन अनुमानेन भ्रान्तेः कारणं सिद्ध्यति। अनुमानम् इति तु किञ्चित् प्रमाणम्। यत् प्रमाणेन सिद्धं भवति तत् सत्यं स्यात् इति कस्यचिदाशंका भवेत्। तदा सिद्धान्ती ब्रूते यद्यपि इदम् अनुमानप्रमाणेन सिद्धं, तथापि इदं सत्यं न भवितुमर्हति। कुतः? यत् अनुमानम् इदं भ्रान्तेः कारणं साधयति, साधनावसरे एव इदम् अनुमानं तम् आत्मनि अध्यस्ततया एव साधयति। तस्मात् तत् सत्यं न भवितुमर्हति इत्याशयः। कथम् अध्यस्ततया एव साधयति इत्युक्ते, अनुमानं सत्यत्वेन तं साधयितुं न शक्नोति। कुतः? यदि सत्यत्वेन साधयति चेत् तर्हि तद् बाधितं भवेत्, अद्वितीयश्रुत्या बाधितं भवेत्। इत्यतः सत्यत्वेन तं कारणं साधयितुं इदम् अनुमानं न शक्नोति। तस्मात् अध्यस्ततया एव साधयति इत्यतः तस्यापि सत्यत्वं नास्ति इत्यवगन्तव्यम्। धर्मिग्राहकमानेन अद्वितीयात्मनि अध्यस्ततया एव सिद्ध्यति इति। इदानीं तत् कारणं किम्? अनुमानेन कारणं किञ्चिदस्तीत्यवगम्यते।
तत्कारणं किम् इति पृष्टे सति तत्र अज्ञानं पूर्वमेव सिद्धं वर्तते। अज्ञानं कथं सिद्धमिति चेत् साक्षिभाष्यत्वेन एव सिद्धं वर्तते। न जानामि इति साक्षिप्रतीतिसिद्धम् अनिर्वाच्यम् अज्ञानमेव तत्। न जानामि इत्यस्माकं सर्वेषाम् अनुभवो वर्तते। अहम् आत्मानं न जानामि इति। एवं साक्षिसिद्धम् अज्ञानं वर्तते। इदानीं यत् कारणं भवति तत् असिद्धं किंचित् कल्पनीयं वा अथवा सिद्धमेव अज्ञानं कारणत्वेन स्वीकार्यं वा इति चेत् असिद्धस्य कस्यचित् अन्यस्य कारणस्य कल्पने गौरवो वर्तते, गौरवदोषो वर्तते। तस्मात् यदि सिद्धस्य अज्ञानस्यैव कारणत्वं कल्प्यते चेत् तत्र लाघवं भवति। यदा सिद्धस्य एव अज्ञानस्य कारणत्वं स्वीकर्तुं शक्यते तर्हि असिद्धस्य वस्त्वन्तरस्य कल्पनं दोषाय एव भवति। इत्यतः साक्षिसिद्धम् अज्ञानमेव कारणत्वेन कल्प्यते। साक्षिप्रतीतिसिद्धम् अनिर्वाच्यम्। इदम् अज्ञानम् अनिर्वाच्यम्, सदसद्भ्याम् अनिर्वचनीयम्। तादृशम् अज्ञानम् एव तत्कारणम्। न चेदम् अभावरूपम्। इदम् अज्ञानम् अभावरूपम् इति केषाञ्चिन्मतम्। किन्तु इदम् अभावरूपं न भवितुमर्हति। ज्ञानस्य नित्यत्वेन तदभावानुपपत्तेः इत्युक्तत्वात् अज्ञानम् अभावरूपं कुतो न भवितुमर्हति इत्युक्ते यदि कश्चन अज्ञानम् अभावरूपम् इति ब्रूते तर्हि सः प्रष्टव्यः अज्ञानम् इत्युक्ते कीदृशस्य ज्ञानस्य अभावः इति। कस्य ज्ञानस्य अभावः इति। ज्ञानशब्दः कदाचित् स्वरूपज्ञानार्थे प्रयुज्यते। आत्मनः स्वरूपभूतं यच्चिद्वर्तते तस्मिन्नर्थे ज्ञानशब्दः प्रयुज्यते। कदाचित् वृत्तिज्ञानार्थे अपि ज्ञानशब्दः प्रयुज्यते। एवं सति अयं ज्ञानाभावः अज्ञानं नाम ज्ञानाभावः इति यो वदति सः एवं प्रष्टव्यः कस्य ज्ञानस्य अभावः। स्वरूपज्ञानस्य अभावो वा वृत्तिज्ञानस्य अभावो वा इति। स्वरूपज्ञानस्य अभावः इति वक्तुं न शक्यते। कुतः? स्वरूपज्ञानस्य नित्यत्वात् तस्य अभावः कदाचिदपि नास्ति।
ज्ञानस्य नित्यत्वेन, ज्ञानस्य नाम स्वरूपस्य चैतन्यस्य नित्यत्वेन तदभावानुपपत्तेः इति उक्तत्वात् तस्य अभावः कदाचिदपि नास्ति। तस्मात् कदाचिदपि अभावः, कदाचिदपि अज्ञानमेव न स्यात्। यदि अज्ञानं नाम स्वरूपज्ञानस्य अभावः, ज्ञानस्वरूपस्य अभावः, तर्हि कदाचिदपि अज्ञानं न भवितुमर्हति। तस्मात् प्रथमो विकल्पः, प्रथमः पक्षः निरस्तः। इदानीं यदि द्वितीयः पक्षः पूर्वपक्षिणा उच्यते चेत् अज्ञानं नाम वृत्तिज्ञानस्य अभावः इति, तदापि तत्र दोषो वर्तते। अज्ञानं नाम वृत्तिज्ञानस्य अभावः इति पूर्वपक्षी वदति। तर्हि सः पूर्वपक्षी प्रष्टव्यः, यदि कस्यचित् अभावस्य ज्ञानम् अपेक्षितं चेत् तत्र अभावस्य यः धर्मी वर्तते, अभावस्य धर्मी नाम कुत्र सः अभावः अस्ति, यत्र सः अभावस्तिष्ठति सः अभावस्य धर्मी इत्युच्यते। अयं धर्मी प्रतियोगी इति अनुयोगी इति शब्देनापि व्यवह्रियते। अपि च अभावस्य प्रतियोगी अपेक्षितः। प्रतियोगी धर्मी इत्युभयोरपि ज्ञानम् अभावस्य ज्ञाने साधनं भवति। धर्मी प्रतियोगी ज्ञानं विना अभावस्य ज्ञानं न भवति। यथा घटाभावः, घटाभावस्य ज्ञानम् अपेक्षितं चेत् तत्र घटः इति अभावस्य प्रतियोगी वर्तते। प्रतियोगिनः ज्ञानम् अपेक्षितम्। अपि च घटाभावः कुत्र वर्तते? भूतले घटाभावः इति भूतलः अभावस्य धर्मी भवति, अनुयोगी भवति। एवं अनुयोगी प्रतियोगिनोः ज्ञानं विना अभावस्य ज्ञानं न भवति। तस्मात् यदि ज्ञानाभावः अज्ञानम् इत्युच्यते तर्हि तस्य अज्ञानस्य अनुभवः कथं भवितुमर्हति इति पूर्वपक्षी प्रष्टव्यः। यदि अज्ञानस्य नाम ज्ञानाभावस्य, तत्र ज्ञानाभावस्य प्रतियोगी कः? ज्ञानं। ज्ञानाभावस्य प्रतियोगी ज्ञानं। ज्ञानाभावस्य अनुयोगी धर्मी कः भवति? यस्य ज्ञानं नास्ति सः ज्ञानाभावस्य अनुयोगी भवति। नाम अहमेव। यदि अहं मम अज्ञानं वदामि, मयि ज्ञानं नास्ति इति वदामि चेत् तत्र अहमेव ज्ञानस्य अनुयोगी भवामि। तस्मात् यदि ज्ञानाभावस्य अज्ञानस्य अनुभवः अपेक्षितश्चेत् तत्र ज्ञानाभावस्य प्रतियोगिनः अनुयोगिनश्च ज्ञानम् अपेक्षितं भवति। यदि
ज्ञानाभावस्य प्रतियोगिनः अनुयोगिनश्च ज्ञानं मयि वर्तते चेत् तर्हि मयि ज्ञानाभावो न भवितुमर्हति। यदि धर्मिप्रतियोगिनोः ज्ञानं मयि अस्ति तर्हि मयि ज्ञानाभावः नास्ति। तस्मात् अहमज्ञः मामहं न जानामि इति प्रतीतिर्न भवितुमर्हति। यदि अनुयोगी प्रतियोगिनोः ज्ञानं नास्ति तथापि अहमज्ञः इति प्रतीतिर्न भवितुमर्हति। कुतः? ज्ञानात् अहमज्ञः इति या प्रतीतिर्वर्तते सा प्रतीतिः पूर्वपक्षिणः मते ज्ञानाभावस्य प्रतीतिः। ज्ञानाभावस्य प्रतीत्यर्थम् अनुयोगी प्रतियोगिनोः ज्ञानम् अपेक्षितं वर्तते। यदि अनुयोगी प्रतियोगिनोः ज्ञानं नास्ति तर्हि अहमज्ञः इति प्रतीतिर्न भवितुमर्हति। अपि च यदि अनुयोगी प्रतियोगिनोः ज्ञानं मयि वर्तते तर्हि मयि ज्ञानाभावो नास्ति इत्यतः अहमज्ञः इति प्रतीतिः ज्ञानाभावप्रतीतिर्भवितुं नार्हति। इति उभयथापि धर्मिप्रतियोगी ज्ञान अज्ञानाभ्यां च, नाम धर्मिप्रतियोगिनोः ज्ञानस्य सत्त्वे धर्मिप्रतियोगिनोः ज्ञानस्य अभावे च व्याघातापत्तेः अहमज्ञः इति ज्ञानाभावस्य प्रतीतेः विरोधो भवति। उभयथापि विरोधो भवति। तस्मात् अज्ञानं नाम वृत्तिज्ञानाभावः इत्ययं पक्षोऽपि निरस्तो भवति। तस्मात् अज्ञानं ज्ञानाभावो न भवितुमर्हति इत्यतः तत्र भावरूपं किञ्चिदज्ञानम् अपेक्षणीयं भवति। नापि भ्रमसंशय तत्संस्कारपरम्परारूपम् अन्ये केचन अज्ञानं नाम भ्रमसंशय तत्संस्कारपरम्परारूपम् इति केषाञ्चिदभिप्रायः। किन्तु इदमपि अज्ञानं न भवितुमर्हति। भ्रमसंशय तत्संस्कारपरम्परा, भ्रमपरम्परा वा संशयपरम्परा वा भ्रमसंशययोः संस्कारस्य परम्परा वा अज्ञानं न भवितुमर्हति। कुतः? अपरोक्षत्वात् अतीतानागतभ्रमसंशयतत्संस्काराणां च अपरोक्षत्वेन ज्ञातुम् अशक्यत्वात्। तत्र हेतुः कुतः? भ्रमस्य वा संशयस्य वा तत्संस्काराणां वा परम्परायाः अज्ञानत्वं न संभवति इत्यत्र हेतुः प्रदर्श्यते। अज्ञानम् अपरोक्षं भवति। अहमज्ञः इतीयं प्रतीतिः इत्ययम् अनुभवः अपरोक्षो भवति। किन्तु भ्रमपरम्परा अपरोक्षा न भवति। कुतः अपरोक्षा न भवति? अस्माभिः एकस्मिन् क्षणे एकः एव भ्रमः अपरोक्षेण अनुभवितुं शक्यते। भ्रमस्य परम्परा इत्युक्ते सति तत्र अतीतभ्रमोऽप्यस्ति, अनागतः भ्रमोऽप्यस्ति। तत्र अतीतानागतानां भ्रमाणाम् अपरोक्षतया प्रतीतिर्न भवति।
इत्यतः भ्रमपरम्परायाः अपरोक्षप्रतीतिर्न भवति। इत्यतः भ्रमपरम्परायाः अज्ञानत्वं निरस्तं भवति। एवमेव संशयपरम्परायाः अपि अज्ञानत्वं निरस्तं भवति। अस्माभिः संशयपरम्परा अपरोक्षतः अनुभवितुं न शक्यते। कश्चन संशयः अपरोक्षतया अनुभवितुं शक्यते, किन्तु संशयपरम्परा इति कदाचिदपि अस्माकम् अपरोक्षानुभवस्य विषयो न भवति। अपि च तत् संस्काराणां परम्परा, संस्काराणां तु अपरोक्षज्ञानं कदापि न भवति। तस्मात् संस्कारपरम्परायाश्च अज्ञानत्वम् अनुपपन्नम्। कुतः अपरोक्षत्वेन ज्ञातुम् अशक्यत्वात्। एतेषां परम्पराः अपरोक्षत्वेन ज्ञातुम् अशक्याः, तस्मात् तेषामपि अज्ञानत्वं न संगच्छते। अपि च भ्रमस्य संशयस्य वा अज्ञानत्वं कुतो न भवति इति चेत् आवरणात्मकत्वात् भ्रमाद्युपादानत्वाच्च अज्ञानं नाम आवरणात्मकं भवति। स्वरूपस्य आवारकम् अज्ञानं भवति। अपि च भ्रमादि उपादानत्वाच्च भ्रमादीनामपि हेतुत्वेन अज्ञानं नाम किञ्चित् अभ्युपेयं भवति। भ्रमः एव कदा भवति? यदा स्वरूपस्य आवरणं वर्तते, आवृते स्वरूपे एव भ्रमः संभवति। तस्मात् भ्रमस्यापि उपादानत्वेन, भ्रमस्य संशयस्य च उपादानत्वेन स्वरूपस्य आवारकं किञ्चित् अभ्युपेयं भवति। तस्मादपि भ्रमादीनाम् अज्ञानत्वं न संभवति। आत्मनो निर्विकारत्वात्। इदानीं कश्चन पृच्छेत्, आत्मा एव भ्रमादीनाम् उपादानं कुतो न भवितुमर्हति? आत्मनः एव भ्रमादीनाम् उत्पत्तिः कुतो न भवति? इत्युक्ते सिद्धान्ती ब्रूते आत्मनः निर्विकारत्वात्। आत्मा स्वयं निर्विकारः इत्यतः आत्मा स्वयं कस्यचित् उपादानं न भवितुमर्हति। इत्यतः भ्रमादीनाम् उपादानकारणभूतं परिणामि किञ्चित् तत्त्वम् अपेक्षितं वर्तते। ततोपि अज्ञानं नाम किञ्चित् वक्तव्यं भवति। अन्तःकरणादेश्च तज्जन्यत्वात्। इदानीम् अन्तःकरणमेव भ्रमादीनाम् उपादानं कुतो न भवति इति कश्चन पृच्छेत्। तस्य उत्तरम् अन्तःकरणम् अपि कार्यं भवति। तस्माद् अन्तःकरणस्यापि उपादानं किञ्चिदभ्युपेयं, तत् अज्ञानम्। अन्तःकरणादेश्च तज्जन्यत्वात्। अन्तःकरणादयः अपि अज्ञानस्यैव कार्याणि भवन्ति। तस्माद् अन्तःकरणादीनां कारणभूतं किञ्चिदज्ञानं वक्तव्यम् इति अज्ञानस्य सद्भावे युक्तयः प्रदर्शिताः। इदानीम् अज्ञानस्य सद्भावे, भावरूपस्य अज्ञानस्य सद्भावे श्रुतयः प्रदर्श्यन्ते। देवात्मशक्तिं स्वगुणैर्निगूढाम् इति गुणवत्वश्रुतेश्च
यत् जगतः भ्रमस्य कारणं वर्तते तत् श्वेताश्वतरोपनिषदि एवमुक्तं भवति। देवात्मशक्तिं सुगुणैर्निगूढाम् इति। अत्र देवात्मशक्तिं देवस्य आत्मनः शक्तिम् इत्यर्थः। देवस्य, देवः नाम आत्मा, द्योतनात्मकत्वात् देवः, चैतन्यस्वरूपः आत्मा, तस्य शक्तिः इदम् अज्ञानम्। इदानीं कश्चन शक्तिः इत्युक्ते अज्ञानमेव इति कथं वक्तव्यं, कथं वक्तुं शक्यते? शक्तिर्नाम आत्मनः स्वरूपमेव कुतो न स्यात् इति कश्चन पृच्छेत्। तस्य समाधानत्वेन उच्यते गुणवत्वश्रुतेश्च स्वगुणैर्निगूढाम् इति गुणवत्वश्रुतिर्वर्तते। या इयम् आत्मनः शक्तिः सा स्वस्य गुणैः निगूढा नाम व्याप्ता वर्तते इत्यर्थः। यदि इयं शक्तिः परमात्मनः स्वरूपमेव तर्हि तत्र गुणाः न सम्भवन्ति। परमात्मनः स्वरूपस्य निर्गुणत्वात् तत्र गुणाः न सम्भवन्ति। तस्मात् गुणवत्वश्रुतेः किम् अवगम्यते इत्युक्ते इयं शक्तिः न परमात्मनः स्वरूपभूता किन्तु परमात्मनि आश्रिता त्रिगुणात्मिका अविद्या इत्यवगम्यते। मायां तु प्रकृतिं विद्यान् मायिनं तु महेश्वरम्। अत्र इदमेव अज्ञानं मायाशब्देन व्यवहृता वर्तते। इंद्रो मायाभिः पुरुरूप ईयते अनृतेन हि प्रत्यूढाः। अत्र अविद्या अनृतम् इति शब्देन उक्ता वर्तते। निहारेण प्रवृत्ताः भूयश्चान्ते विश्वमाया निवृत्तिः इत्यादि श्रुतिभ्यश्च माया विद्या अनिर्वाच्यम् अनृतं तत्त्वज्ञाननिवर्त्यं च अज्ञानमेव स्वपराध्यासे कारणम् इत्यादि श्रुतिभ्यः इत्येतानि अविद्यायाः सद्भावे श्रुतिप्रमाणानि भवन्ति। माया अविद्या इदमेव अज्ञानं माया अविद्या इत्यादिभिः शब्दैर्व्यवह्रियते। अनिर्वाच्यम् इयं माया अनिर्वाच्यं भवति, सदसद्भ्याम् अनिर्वचनीयं भवति। सच्चेन्न बाध्येत असच्चेन्न प्रतीयेत इत्यतः सदसद्भ्याम् अनिर्वचनीयम्। अनृतम् इदम् अनृतं नाम मिथ्या। तत्त्वज्ञाननिवर्त्यं तत्त्वज्ञानेन निवर्त्यं तस्मादेव अज्ञानम् इत्युच्यते। अज्ञानम् इत्युक्ते न ज्ञान अभावः। तत्र नञर्थाः षट् प्रकीर्तिताः इत्युच्यते। तत्सादृश्यम् अभावश्च इत्यादयः षट् नञर्थाः प्रकीर्तिताः वर्तन्ते। सादृश्यार्थे, अभावार्थे,
विरोधार्थे, अप्राशस्त्यार्थे, अल्पार्थे, अन्यार्थे एवं षट् नञर्थाः व्याकरणशास्त्रेषु प्रसिद्धाः वर्तन्ते। येषु अर्थेषु अज्ञानम् इत्यत्र यः नञ् वर्तते तस्य नञः कोऽर्थः इत्युक्ते नञः अर्थः अभावो न भवति, अभावार्थे नञ् न स्वीक्रियते, किन्तु विरोधार्थे नञ् स्वीक्रियते। विरोधार्थे नञ्, तस्मात् न ज्ञानम् अज्ञानम् इत्युक्ते ज्ञानविरोधी इत्यर्थः, न तु ज्ञानाभावः। ज्ञानविरोधी कथं ज्ञानविरोधी भवति इति चेत् कस्य केन ज्ञानेन सह अस्य अज्ञानस्य विरोधो वर्तते, न तु स्वरूपज्ञानेन। स्वरूपज्ञानेन सह अज्ञानस्य विरोधो नास्ति। इदानीमपि स्वरूपज्ञानं वर्तते, तथापि अज्ञानम् अस्ति। अज्ञानस्य भासकत्वेन, अज्ञानस्य साक्षित्वेन स्वरूपज्ञानम् इदानीमपि तिष्ठति इत्यतः स्वरूपज्ञानेन सह अज्ञानस्य विरोधो नास्ति, किन्तु वृत्तिज्ञानेन सह अज्ञानस्य विरोधो वर्तते। तस्मात् अत्र अज्ञानम् इत्यत्र ज्ञानशब्देन वृत्तिज्ञानं स्वीकार्यं, न तु स्वरूपभूतं ज्ञानं। वृत्तिज्ञानस्य विरोधि अज्ञानम्। तत्त्वज्ञाननिवर्त्यं, तत्त्वज्ञानं नाम अखण्डाकाराया वृत्तिर्वर्तते। वेदान्तप्रमाणजन्या या अखण्डाकारा वृत्तिर्वर्तते, तया वृत्त्या अस्य अज्ञानस्य निवृत्तिर्भवति इत्यतः ज्ञानविरोधी इदम् अज्ञानम्। इदमेव अज्ञानं स्वपराध्यासे कारणम्। तत्र वेदान्ते अज्ञानम् अध्यासस्य कारणम् इत्युच्यते। एवं सति अज्ञानम् अध्यस्तं वा न वा इति चेत् अज्ञानम् अपि अध्यस्तमेव अस्ति। यदि अज्ञानं मिथ्या तर्हि अज्ञानमपि अध्यस्तम् इत्यङ्गीकार्यं भवति। एवं चेत् अज्ञानस्य अध्यासः कथं निर्वहति? अज्ञाने सत्येव अन्यस्य कस्यचित् अध्यासो भवितुमर्हति। एवं सति अज्ञानस्य अध्यासार्थम् अज्ञानस्य अध्यासस्य निर्वाहः कथं भवति? अस्य समाधानं वेदान्ते एवमुच्यते, अज्ञानं स्वपरनिर्वाहकम् इति। अज्ञानं स्वस्यापि अध्यासं प्रयोजयति, अन्यस्यापि अध्यासं प्रयोजयति इत्यतः अज्ञानं स्वपरनिर्वाहकम् इति वेदान्ते निश्चयः। तस्मादेव उक्तं स्वपराध्यासे कारणम्। इदमेव अज्ञानं स्वस्याप्यध्यासे कारणं भवति, अन्यस्याप्यध्यासे कारणं भवति। एवं सिद्धान्तः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।
ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ.